ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यम् अथ द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुरा कथं श्रीकृष्ण चरणाम्बोजं स्मर दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात् पालिता गोपसुन्दर्यः सकृष्णः क्वापि नो गतः। त्वं तु भक्तिः प्रिया तस्य सततं प्राणतोऽधिका त्वया हुतस्तु भगवन् याति नीचगृहेष्वपि। सत्यादि त्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिर्ब्रह्मसायुज्यकारिणी इति निश्चित्य चिद्रूपः सद्रूपं त्वं ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वं तदाज्ञापयत कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो भूधरेस्तदा मुक्तिं दास्यं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानविरक्तिं च सह कृत्वा गता भुवि कृतादिद्वापरस्यन्तं महानन्देन संस्थिता। कलौ मुक्तिः क्षयं प्राप्ता पाखण्डा मयपीडिता त्वदायज्ञा गता शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता त्वया पिचात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयैमौ च पार्श्वे स्वस्यैव रक्षितौ। उपेक्षातः कलौ मन्दो वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्च त्वमुपायं चिन्तयाम्यहम्। कलिना सदेशः कोऽपि युगो नास्ति वरानने तस्मिं त्वं स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मां स्थिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरेर्दास लोके त्वं न प्रवर्तये। तदन्वितां सये जीवा भविष्यन्ति कलाभिः पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसति भक्तिः सर्वथा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा भक्तयुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिर्भक्त्या कृष्णः पुरः स्थितः। भक्तिद्रोहकराये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं व्रतैरलं तीर्थैरलं योगैरलं मखै अलं ज्ञानकथालापैर्भक्तिरेकैव मुक्तिदा। सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा। कृपालु न त्वया साधो मद्बाधा ध्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय बोधय। श्रुत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेवे कराग्रेण विमर्दयन्। मुखं संयुज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुद्धतां शीघ्रं रे वैराग्यप्रबुद्धताम्। वेदवेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बुध्यमानौ तदा तेन कथंचिच्चोत्थितौ बलात्। नेत्रैरनवलोकन्तौ जृम्बन्तौ सालसा भुवौ बकवत फलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ। क्षुतिक्षामौ तौ निरीक्षैव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मयेति च। अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निति गोविन्द स्मारयामास भार्गव। व्योमवाणी तदैवाभून्मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्म विदास्यन्ति साधवः साधुभूषणः। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः गमिष्यति क्षणाद् भक्तिः सर्वतः प्रसरिष्यति इत्याकाशवतः स्पष्टं तत् सर्वैरपि विश्रुतं। नारदो विस्मयं लेभे नेदं ज्ञातमिति ब्रुवन्। नारद उवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत् साधनं कार्यं येन कार्यं भवेत् तयोः। क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया। श्रुत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान्। वृत्तान्तः श्रूयते सर्वे किञ्चिन्निश्चित्य नोच्यते असाध्यं केचन प्रोचुर्दुर्गेयमिति चापरे। मुखीभूतास्तथान्ये तु कियन्तस्तु पलायिताः हाहाकार महानासीत् त्रैलोक्ये विस्मयावह। वेदवेदान्तघोषैश्च गीतापाठैर्विबोधितं भक्तिज्ञानविरागाणां नोदति क्षत्रिकं यदा। उपयो नापरोस्तीति कर्णे कर्णे जपञ्जनः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुमितरैरिह मानुषैः एवं ऋषिगणैः पृष्टिर्निर्णयोक्तं दुरासदम्। ततश्चिन्तातुरः सोऽथ वदरी वनमागतः
तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः। तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासानुवाच मुनिसत्तमः। नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो भवत् कुमारा ब्रुवतं शीघ्रं कृपां कृत्वा ममोपरि। भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुतः पञ्चहाय न संयुक्तः पूर्वेषामपि पूर्वजः सदा वैकुण्ठनिलया हरिकीर्तन तत्परः लीलामृतरसोन्मत्तः कथा मात्रैकजीविनः हरिः शरणमेवं हि नित्यं येषां मुखे वचः अतः कालसमादिष्टा जरायुष्मन्न बाधते येषां भ्रुभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यो यत्कृपातः पुरं गतौ। अहो भाग्यसयोगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरेः अशरीरगिरोक्तं यत् तत् किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रभुवन्तु सविस्तरम् भक्तिज्ञानविरागाणां सुखमुत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः। कुमारावचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारद धन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानामग्रणिर्योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि घटते कृष्णदासस्य भक्तेः संस्थापना सदा। ऋषिभिर्बहवो लोके पन्थानः प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थः स तु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत् पुरा तदुच्यते शृणुष्वाद्य स्थिरचित्तः प्रसन्नदिः द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञश्च ते तु कर्म विसूचकाः सत्कर्म सूचको नूनं ज्ञानयज्ञः स्मृतो बुधेः श्रीमद्भागवताल्लापः स तु गीतः सुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयोः कष्टं सुखं भक्तिर्भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलिर्दोषा इमे सर्वे सिंहशब्दाद्वृका इव ज्ञानवैराग्यसंयुक्ता भक्तिः प्रेमरसावहा प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति। नारद उवाच वेदवेदान्तघोषैश्च गीतापाठे प्रबोधितं भक्तिज्ञानविरागाणां नोदति क्षत्रिकं यदा श्रीमद्भागवताल्लापा तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयं हेनं भवन्तु मोघदर्शनः विलम्बो नात्र कर्तव्यः शरणागतवत्सलः। कुमारावचुः वेदोपनिषदां सारज्जाता भागवती कथा अत्युत्तमा ततो भाति पृथक् भूता फलाकृतिः आमूलाग्रं रसस्तिष्ठन्नास्ति न स्वाद्यते यथा स भूयः सम्पृथक् भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिर्न स्वादायोपकल्पते पृथक् भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्यतिष्ठति पृथक् भूता च सा मिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसु स्नाते गीताया अपि कर्तरि परितापवती व्यासे मुह्यते ज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीय श्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम्। नारद उवाच यद्दर्शनं च विनिहन्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवर्धितानां निशेषशेषमुखगीतकथैकपानः प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय तदोदयते विवेकः भाग्योदयेन बहुजन्म समर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय तदोदयते विवेकः नाशं विधाय तदोदयते विवेकः। जय जय श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये कुमार नारद संवादो नाम द्वितीयोऽध्यायः।